अष्टत्रिंशत् सर्गः चूडामणिप्रदानम्। ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः। युक्तरूपं त्वया देवि भाषितं शुभदर्शने तादृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वान्न त्वं समर्थासि सागरे व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतम्। द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शम् इति जानकी। एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काः ह्यन्या त्वामृते देवि ब्रूयाद्वचनमीदृशम्। श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवि भाषितं च ममाग्रतः कारणे बहुभिर्देवि रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत् समुदीरितं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवो येति सीता हनुमते ददौ लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान् महोदधेः सामर्थ्यादात्मनश्चैव मयैतत् समुदीरितम् इच्छामि त्वां समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यतैतदुदाहृतम् यदि नोत्सहसे यातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छ त्वं जानीयाद्राघवो हि तत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठम् अभिज्ञानं ब्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे तथा तापसाश्रमवासिन्याः राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे मन्दाकिन्या दूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना ममाङ्के समुपाविशम् ततो मां समायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसं धारयन् स च मां काकस्तत्रैव परिलीयते च न चाप्युपारमन् मांसाद् भक्षाति बलिभोजनः उत्कर्षन्त्यां च रशनां क्रुद्धायां मयि पक्षिणि श्रंस्यमाने च वसने ततो दृष्टा त्वया ह्यहं त्वयापहसिता चाहं क्रुद्धा संलज्जिता तथा भक्षगर्भेण काकेन धारिता त्वामुपागता ततः श्रान्ता हनुमत् सङ्गमासीनस्य तवाविशं क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायसं न प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां राघवाङ्कात् समुत्थितां वायसः सहसागम्य विरराद स्तनान्तरे पुनः पुनरतोत्पत्य विदधारसमामृशम् तदा समुक्षितो रामो मुक्तैषोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया स मया बोधितः श्रीमान् सुखसुप्ता परन्तपः स मां दृष्ट्वा महाबाहुर्विदुन्नां स्तनयोस्तदा आशीर्षैव क्रुद्धः श्वसन् वाक्यमभाषत तेन तेनागनासोरु विक्षतं वै स्तनान्तरम् कः क्रीडति स रोषेण पञ्चवक्त्रेण भोगिनी वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः मामेवाभिमुखं स्थितं पुत्र किल स शक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्धितेक्षणः वायसे कृतवान् क्रूरं मतिमतां वरः तदर्भं संस्तराद्गृह्य
ब्राह्मेणास्त्रेण योजयत् स दीप्तैव कालाग्निर्जज्ज्वालाभिमुखो द्विजम् स तं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सो अम्बरे अनुजगामहुः अनुसृप्तस्तदा काको जगाम विविधां गतिम् त्राणकाम इमं लोकं सर्वं वै विचचारः स पित्रा च परित्यक्तः सुरैः सर्वैर्महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः स तं निपतितं भूमौ वै शरण्य शरणागतम् तदाहमपि काकुत्स्थः कृपया पर्यपालयत् परिद्यूनं विवर्णं च स तमायान्तमब्रवीत् मोघं कर्तुं न शक्यं तु भ्राममस्त्रं तदुच्यताम् हिनस्तु दक्षिणाक्षी त्वच्छर इत्यथ सोऽब्रवीत् ततस्तस्याक्षी काकस्य हिनस्ति स्म स दक्षिणं दत्त्वा स दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः तदा प्रभृति काकानाम् एकमक्षीति विश्रुतम् स रामाय नमस्कृत्वा राज्ञे दशरथाय च निःसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम् मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरे त्वत्तः क्षमसे तं महीपते स कुरुष्व महोत्साहः कृपां मयि नरश्रभ त्वया नाथवती नाथ ह्यनाथा इव दृश्यते आनृशंस्यं परो धर्मस्त्वत्त एव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं भर्तारं स समुद्राय धरण्या वासवोपमम् एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयति राघवः न नागा नापि गन्धर्वाणासुरा न मरुद्गणाः रामस्य समरे वेगं शक्ताः प्रतिसमीहितुम् तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः किमर्थं न शरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरावेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न मां वीरः परित्राति महाबलः यदि तव पुरुषव्याघ्रौ वायुवाग्नि समतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परं तपौ वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितम् अताब्रवीन् महातेजा हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामो देवी सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मण परितप्यते कथंचित् भवती दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तम् अनिन्दिते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां सस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षि नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिंश्च सीता सुरसुतोपमा उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमं कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय सजस्य सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्याम् अपि दुर्लभं पितरं मातरं चैव सम्मान्य विप्रसाद्य च अनुप्रवाचितो रामं सुमित्रायेण सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखम् अनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहु मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् क्रियमाणां तदा वीरो न मां वेद स लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रप्रियश्रेष्ठः सदृशश्वशूरस्य मे मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो भुरि यस्यां तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत्
सममासाय कुशलं वक्तव्यो वचनान् मम मृदु नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्त्वत् समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाश्च मे नाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्य पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतः स्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं शरीरेण तु विष्टितः मणिवरम् उपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे इति श्रीमद् रामायणे सुन्दरकाण्डे 38 सर्गः।